श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 14 सर्गः। निशाचरेन्द्रस्य निशम्य वाक्यम् सकुम्भकर्णस्य च गर्जितानि विभीषणो राक्षसराजमुख्यम् उवाच वाक्यम् हितमर्थयुक्तम्। वृतो हि बाह्वन्तरभोगराशिः चिन्ताविषः सुस्मिततीक्ष्णदंष्ट्रः पञ्चाङ्गुली पञ्चशिरोतिकायः सीतामहाहिः तव केन राजन्। यावन्नलङ्कां समभिद्रवन्ति वलीमुखाः पर्वतकूटमात्राः दंष्ट्रायुधाश्चैव नखायुधाश्च प्रदीयतां दाशरथाय मैथिली। यावन्न गृह्णन्ति शिरांसि बाणाः रामेरिता राक्षसपुङ्गवानां वज्रोपमा वायुसमानवेगाः प्रदीयतां दाशरथाय मैथिली। न कुम्भकर्णेन्द्रजितौ न राजा तथा महापार्श्वमहोदरौ वा निकुम्भकुम्भौ च तथातिकायः स्थातुं न शक्ता युधि राघवस्य। जीवंस्तु रामस्य न मोक्ष्यसे त्वं गुप्तः सवित्राप्यथवा मरुद्भिः। न वासवस्याङ्कगतो न मृत्योः नभो न पातालमनुप्रविष्टः। निशम्य वाक्यन्तु विभीषणस्य ततः प्रहस्तो वचनं बभाषे। ननो भयं विद्म न दैवतेभ्यः न दानवेभ्यो ह्यथवा कुतश्चित्। न यक्षगन्धर्वमहोरगेभ्यः भयं न संख्ये पतगोत्तमेभ्यः। कथं नु रामाद्भविता भयं नः नरेन्द्रपुत्रात् समरे कदाचित्। प्रहस्तवाक्यं त्वहितं निशम्य विभीषणो राजहितानुकाङ्क्षी। ततो महात्मा वचनं बभाषे धर्मार्थकामेषु निविष्टबुद्धिः। प्रहस्त राजा च महोदरश्च त्वं कुम्भकर्णश्च यथार्थजातं ब्रवीथ रामं प्रति तन्न शक्यं यथा गतिः स्वर्गमधर्मबुद्धेः। वधस्तु रामस्य मया त्वया वा प्रहस्त सर्वैरपि राक्षसैर्वा कथं भवेत् अर्थविशारदस्य महार्णवं तर्तुमिवाप्लवस्य। धर्मप्रधानस्य महारथस्य इक्ष्वाकुवंशप्रभवस्य राज्ञः प्रहस्त देवाश्च तथाविधस्य कृत्येषु शक्तस्य भवन्ति मूढाः।
तीक्ष्णानता यत्तव कङ्कपत्राः दुरासदा राघव विप्रमुक्ताः भित्वा शरीरं प्रविशन्ति बाणाः प्रहस्ता तेनैव विकथसे त्वम् भित्वा न तावत् प्रविशन्ति कायम् प्राणान्तकास्ते शनितुल्यवेगाः सिताः शरा राघव विप्रमुक्ताः प्रहस्ता तेनैव विकथसे त्वम् न रावणो नातिबलः त्रिशीर्षः न कुम्भकर्णोऽस्य सुतो निकुम्भः न चेन्द्रजिद्दाशरथिं प्रसोढुं त्वं वारणे शक्रसमं समर्थः देवान्तको वापि नरान्तको वा तथातिकायोतिरथो महात्मा अकम्पनश्चाद्रिसमानसारः स्थातुं न शक्ता युधि राघवस्य अयं हि राजा व्यसनाभिभूतः मित्रैरमित्रप्रतिमैः भवद्भिः अन्वास्यते राक्षसनाशनार्थे तीक्ष्णः प्रकृत्या ह्यसमीक्ष्यकारी अनन्तभोगेन सहस्रमूर्धना नागेन भीमेन महाबलेन बलात् परिक्षिप्तमिमं भवन्तः राजानमुत्क्षिप्य विमोचयन्तु यावद्धि केशग्रहणात् सुहृद्भिः समेत्य सर्वैः परिपूर्णकामैः निगृह्य राजा परिरक्षितव्यः भूतैर्यथा भीमबलैर्गृहीतः संहारिणा राघवसागरेण प्रच्छाद्यमानस्तरसा भवद्भिः युक्तस्त्वयं तारयितुं समेत्य काकुत्स्थपातालमुखे पतन् सः इदं पुरस्यास्य स राक्षसस्य राज्ञश्च पथ्यं स सुहृज्जनस्य सम्यग्हि वाक्यं स्वमतं ब्रवीमि नरेन्द्रपुत्राय ददाम पत्नीम् परस्य वीर्यं स्वबलं च बुद्ध्वा स्थानं क्षयं चैव तथैव वृद्धिं तथा स्वपक्षेऽप्यनुमृश्य बुद्ध्या वदेत् क्षमं स्वामिहितं च मन्त्री इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 14 सर्गः।